शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यम्। शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्यः। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। मण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। न भोगेन योगेन वा वाजिराजो न कान्तामुखेनैव वित्तेषु चित्तम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेही यतिर्भूपति ब्रह्मचारी च गेही। लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ఓం శ్రీ గురుభ్యో నమః. నా ఈ స్తోత్రం కనుక మీకు నచ్చితే లైక్, షేర్, కామెంట్ మరియు సబ్స్క్రైబ్ చేస్తారని ఆశిస్తున్నానండి. ధన్యవాదాలు. థ్యాంక్ యూ ఫర్ వాచింగ్.